हितबुद्धि करि न केसवा नारायण माधव मन्निन् सु गोविन्द विष्णु वन्निं गोविन्द विष्णु मधुसूदन वन्निलत्रिविक्रमो वामन श्रीधर सन्नुतिं च हृषिकेश सारे पुपद्मनाः वन्दिलप्त्रिविक्रमो वामना श्रीधर सन्नुतिं च हृषिकेश युपद्मनाः मश्च कूर्मपराः मधुष्य सिंहवामना हितस बरा, रामरामराम हितबुद्धिकलिकी कण्ठिमिदाोदरा सङ्कर्षण वासुदेव जनार्थना तुण्टे पुरुषोत्तम अधोक्ष जनारसिंहम जण्डवाय कुवच्युत जनार्दन मत्स्य कूर्मष्य सिंह वामना इत्सरामर हल श्रीकृष्णराय ए श्री वेङ्कट इन्दिरा रापेन्द्र हरिमो हल श्रीकृष्णराय ए श्री वेङ्कट मो सर्वे सनन्त मस्य कूर्मवराः मनुष्यसिंहवामना एत्स राम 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 हितबुद्धि